अम्मे नारायणा देवी नारायणा लक्ष्मी नारायणा भद्रे नारायणा अम्मे नारायणा देवी नारायणा लक्ष्मी नारायणा भद्रे नारायणा। देवी नारायणीयं दशकं 22 कृष्णकथा। श्रियः पतिर्गोमलमूत्रगन्धिन्यस्तप्रभो गोपकुले विषण्णः कृष्णाभिधो वत्सबकादिभीतो रुदन् सदा देवि निनाय बाल्यम्। हैयङ्गवीनं मथितं पयश्च गोपीर्विलज्जः सततं ययाचे स चाम्बया घोरसचौर्यचुञ्चू रुलुखले पाशवरेण बद्धः। वनेषु भीमातपशुष्कगात्रो गाश्चारयन् कण्टकविद्धपादः वन्याम्बुपायी फलमूलभक्षी दिने दिने ग्लानिमवाप कृष्णः। दैवेनामुक्त स च गोपदास्यादक्रूरनीतो मथुरां प्रविष्टः। कंसं निहत्यापि हताभिलाषस्तत्रोग्रसेनस्य बभूव दासः। दृष्ट्वा जरासन्धचमुं भयेन सबन्धुमित्रो मधुरां विहाय धावन् कथञ्चित् बहुदुर्गमार्तः सद्वारकाद्वीपपुरं विवेश। स रुक्मिणीं जाम्बवतीं च भामां कन्यास्तथाद्यष्टसहस्रमन्याः समुद्वहन् सस्मितनर्मलापः क्रीडामृगोऽभूत् सततं वधूनाम्। सदस्युवृत्तिस्त्रिदिवाज्जहार भामानियुक्तः सुरपारिजातम् सत्या च तङ्गो वृषवत्सरोषं बद्ध्वा तरौ दुर्वचसाभ्यषिञ्चित्। श्रीनारदायातिथये तया स दत्तोत्थमुक्तो मुनिना च नीतः ततस्तयोस्मै कनकं प्रदाय पुनर्गृहीतस्त्रपयोपमौनम्। सूतिगृहद्भीष्मकजासुते सा प्रद्युम्ननाम्नीश्वरि शम्बरेण हृते शिशौ निर्मथिताभिमान उच्चैरुदं स्वां शरणं प्रपन्नः। पुत्रार्थिनीं जाम्बवतीमपुत्रां सतोषयिष्यन्नुपमन्युशिष्यः मुण्डी च दण्डी च शिवस्य शैले मन्त्रं जपन् घोरतपश्चकार। वरेण भर्गस्य दशात्मजांस प्रासूत सर्वादयिताश्च सौरेः तथैव लब्ध्वा स सुतायुतानि सुखन्नलेभे निजकर्मदोषात्। शापादृशीणां धृतराष्ट्रपत्न्याश्चान्योन्यवैरेण कृताः वेषु सर्वे हताहन्तकुलं यदूनां महत्प्रदग्धं वनमग्निनेव। व्याधेषु विद्धो मृतिमापकृष्णः कुशस्थली चाब्धिजलाप्लुताभूत् हाजह्रिरेदस्युभिरेण साष्ट वक्रस्य शापेन यदुस्त्रियश्च। एवं हरिः कर्मफलान्यभुङ्क्त न कोऽपि मुच्येत च कर्मबन्धात्। दुःखं त्वभक्तस्य सुदुःसहं स्यात् भक्तस्य ते तत् सुसहं भवेच्च। जानास्यहं ते पदयोरभक्तः भक्तो नु किं वेति न चैव जाने। त्वं सर्वशक्ता कुरु मां सुशक्तं सर्वत्र भूयोऽपि शिवे नमस्ते। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय
गोविन्दाय नमो नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते। जय आदिपराशक्ति की जय।